स्लो रेंडिशन एकोनविंशं दशकं 19th दशकं दक्षोत्पत्ति वर्णनं पृथुस्थो एकोनविंशं दशकं 19th दशकं दक्षोत्पत्ति वर्णनं पृथोस्तु नप्ता पृथु धर्म कर्मठः प्राचीन बर्हिर् युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत् त्वत्करुणाङ्कुरानिव पितुः शुश्रूषानिरतस्य शासनात् भवत्तपस्या निरता दशापि ते पयोनिधिं पश्चिमम् एत्य तत्तटे सरोवरं सन्दृदृशुः मनोहरं सन्दृदृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवक दर्शनादृतः प्रकाशम् आसाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवम् स्तवं जपन्तस्तम् अमी स्तवं जपन्तस्तम् अमी जलान्तरे भवन्तमाशे विशतायुतं समाः भवत् सुखास्वाद रसात् अमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषां मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसाम् प्रकाशमागाः पतगेन्द्रवाहनः विराजी चक्रादि वरायुधांशुभिर् भुजाभिराष्टाभि रुदञ्चितद्युतिः प्रचेतसां तावद् अयाचतामपि त्वमेव कारुण्यभरात्
वरान् अदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तक्षणाच्च मां प्रयास्यथ इति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयाम् अवाप्य तां त्वदुक्तकालं सुखिनोभिरेभिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधस्त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये दक्षोत्पत्तिवर्णनं नाम 19 दशकं समाप्तम्। अथ पञ्चमस्कन्धपरिच्छेदः 20 दशकं 20th दशकं ऋषभयोगीश्वरचरितवर्णनं। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजाद् उदितो हिनाभिः त्वां दृष्टवान् इष्टदम् इष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्त्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्ये अहमिति ब्रुवाणस्तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो अभूत् ऋषभाभिधानः अलोक सामान्य गुणप्रभाव प्रभाविताशेष जनप्रमोदः त्वयि त्रिलोकीभृति राज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वत् उत्कर्ष कृतात् अमर्षाद्ववर्ष न अस्मिन् अजनाभवर्षे
यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन व्यदधाः सुवर्षम् जितेन्द्रदत्तदां कमनीं जयन्तीम् अथोद्वहन् आत्मरताशयोऽपि अजीजनस्तत्र शतं तनूजात् येषां क्षितीशो भरतो अग्रजन्मा नवाभवन् योगिवरा नवान्ये त्वत्पालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्रास्तपोबलात् भूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वित मुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्त पिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीम् आत्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरान् आप्य परं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् मम अपाकुरु वातनाथ। इति श्रीमन्नारायणीये ऋषभयोगचरितवर्णनं नाम 20 दशकम्।